ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य तत्र मङ्गलाचरणविचारे वयं स्मः। गतपाठः द्वितीयः पाठः प्रवृत्तः, अयञ्च पाठः तृतीयः अद्य आरभ्यमाणः वर्तते। एतावता मुनित्रयं नमस्कृत्य इत्यादिमङ्गलश्लोकस्य तत्र अन्वयमुखेन व्याख्यात्रा व्याख्यानं क्रियमाणं वर्तते। तत्र इयं वैयाकरणसिद्धान्तकौमुदी मुनित्रयं नमस्कृत्य एतावत्पर्यन्तम् उक्त्वा ततः परं तदुक्तिः परिभाव्य च इति वाक्ये परिभाव्य इत्यस्य अर्थविचारः अग्रे क्रियमाणः वर्तते। विरच्यते इत्यस्य क्रियापदस्यापि विचारः पूर्वं कृतः वर्तते। तत्र परिभाव्य इत्यस्य अर्थद्वयं कथम् उपस्थितं भवति तस्य विषये किञ्चित् चिन्तनं कृत्वा प्रामाण्यद्वयं प्रदाय तत्र कथयन्नस्ति। नाम परिभाव्य इत्यस्य अर्थद्वयस्य प्रतीतिः भवति। चिन्तनं कृत्वा अपि च तिरस्कारं कृत्वा पश्यन्तु। व्याख्यानम् अनुसरामः। तदुक्तिः परिभाव्य च इत्यतः आरभ्य कथयति तस्य मुनित्रयस्य उक्तयः तदुक्तयः सूत्रवार्तिकभाष्यात्मकग्रन्थरूपवाक्यावलयः ताः परिभाव्य च अर्थात् सम्यक् आलोच्य च इत्यर्थः इति अस्माभिः ह्यः पठितं। ततः परं भूधातोः स्वार्थिकनिजन्ताद्रूपम् इति परिभाव्य इत्यस्य शब्दस्य सामान्येन रूपसिद्धिविचारः अपि गतपाठे अस्माभिः कृतः। चुरादौ हि तत्र नाम कथं चिन्तनार्थः भवति तत्र कथयति चुरादिगणे भुवः अवकल्कने इति भूधातोः अवकल्कनं नाम चिन्तनं इति भूधातोः तत्र भू इति धातुः कश्चन चुरादिगणे अपि पठितः। तस्य अवकल्कनार्थः नाम चिन्तनार्थः वर्तते। अतः इत्यत्र ण्यन्तभूधातोः चिन्तनार्थकत्वमपि वक्ष्यते मूलकृता एव। नाम तत् चुरादिगणे वक्ष्यते नाम तस्य वचनं करिष्यते इत्यर्थः। एवं तर्हि परिभाव्य च इत्यत्र परि उपसर्गपूर्वक सः भूधातुः यदि गृह्यते चुरादिगणस्थः अवकल्कनार्थः अवकल्कनं नाम चिन्तनार्थकः तर्हि परिभाव्य च अर्थात् सम्यक्तया चिन्तनं कृत्वा सम्यक्तया आलोच्य इति अर्थः अपि समुद्भूतः भवति। एवं खलु। ततः कथयति अग्रे अयमपि विचारः ह्यः एव कृतः आसीत् अस्माभिः। न च अनादरः परिभवः परिभावस्तिरस्क्रिया इति कोशविरोधः शङ्क्यः। अत्र पर्युपसर्गपूर्वकभूधातुः तत्र चिन्तनार्थः भवति चिन्तनार्थकः भवति इति भवद्भिः धातुपाठस्य अर्थनिर्देशप्रामाण्यमादाय कथ्यमानं वर्तते। तत्र तु कोशे भिन्नः एव अर्थः दृश्यते। पर्युपसर्गपूर्वकः यः भूधातुः वर्तते तस्मात् परिभावः इति शब्दः पर्युपसर्गपूर्वकभूधातोः घञ् इति प्रत्ययं कृत्वा परिभाव इति शब्दः यः निर्मितः वर्तते तस्य परिभाव इत्यस्य शब्दस्य
तत्र तिरस्कारः इति अर्थः उक्तः वर्तते कोशे। अतः कथम् अत्र अर्थसाम्यं कर्तव्यं, विरोधः खलु जायते। कथयति अग्रे, कोशस्य अण्यन्तभूधातुविषयत्वात् परौ भुवो अवज्ञाने इति सूत्रेण तिरस्कारार्थे वर्तमानात् अण्यन्तात् पूर्वक भूधातोः भावे घञ् परिभावशब्दस्य व्युत्पत्त्यवगमात् इति। एवं खलु, नाम कोशे तु परिभाव इति शब्दः यः उक्तः वर्तते तत्र तु वस्तुतः तिरस्कारार्थः एव वर्तते। एवं किल, कुतः, यतः तादृशपरिभावशब्दस्य विषये अपि ग्रन्थकारेण काचित् विशिष्टा व्यवस्था कृता वर्तते। का सा विशिष्टा व्यवस्था चेत् ग्रन्थकारेण नाम सूत्रकारेण उच्यते परौ भुवो वज्ञाने इति एकं सूत्रमेव वर्तते। वयं सूत्रं तद् अग्रे पठिष्यामः, प्रकरणे पठिष्यामः। तेन उच्यते, किम् उच्यते इति सूत्रेण तिरस्कारार्थे अवज्ञानं भवति तिरस्कारः। अतः तस्मिन् तिरस्कारार्थे वर्तमानात् ण्यन्तात् नाम भूधातुः यः वर्तते णिजन्तः भावी इति, तस्मात् परिपूर्वकभूधातोः नाम परि उपसर्गपूर्वकात् तादृशात् धातोः ण्यन्तात् भावे घञ् प्रत्ययः विधीयते। भावार्थे, भावः नाम कः इति सर्वमपि अग्रे वक्ष्यते। भावे घञ् परिभावशब्दस्य व्युत्पत्त्यवगमात् नाम परिभावशब्दस्य व्युत्पादनं तत्र कृतं वर्तते। सूत्रकारेणैव तादृशः निर्देशः कृतः वर्तते। अतः कोशे उक्तः अर्थः यः वर्तते परिभाव इति शब्दस्य, सः व्याकरणव्युत्पत्त्यनुसारम् एव वर्तते। अतः तत्र विरोधः तु यः कोऽपि न शङ्कनीयः, नास्ति तत्र विरोधविषयः। कुतः, यतः तत्र परि उपसर्गपूर्वक भूधातुः चिन्तनार्थकपरः भवति सत्यं, परन्तु तत्र विशेषेण परि उपसर्गपूर्वक णिजन्तात् भूधातोः यदा तत्र घञ् प्रत्ययः विधीयते, सः प्रत्ययः अवज्ञानार्थे विहितः वर्तते। घञ् प्रत्ययः कोशे परिभाव इति शब्दः वर्तते। प्रकृते तु मङ्गले तु मङ्गलाचरणे तु परि उपसर्गपूर्वक भूधातोः तत्र घञ् प्रत्ययः वर्तते। क्षन्तव्यः, घञ् क्त्वा प्रत्ययः वर्तते मङ्गलाचरणे। परि उपसर्गपूर्वक भू णिजन्तधातोः क्त्वा प्रत्ययः, तस्य क्त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः जातः वर्तते। समासेनै पूर्वे क्तो लिप् इति तद् ल्यप् प्रत्ययविधायकं सूत्रमपि अस्माभिः अग्रे सविस्तरं पठिष्यते। एवं तर्हि कोशार्थः अपि युज्यते। प्रकृते विद्यमानः यः परि उपसर्गपूर्वक भूधातुः प्रयुक्तः वर्तते तस्य चिन्तनार्थः अपि युज्यते। अस्तु, अग्रे किं कथयन्ति तत् पश्यामः। एवञ्च तदुक्तीः इति तच्छब्दस्य नाम तेषाम् उक्तयः तदुक्तयः, ताः तदुक्तीः इत्यत्र यः प्रयुक्तः वर्तते तच्छब्दः। तच्छब्दः कुत्र प्रयुक्तः वर्तते? तदुक्तिः इत्यत्र तद् यस्य विग्रहे तेषाम् इति रूपेण श्रवणं भवति। तेषाम् उक्तयः तदुक्तयः, ताः तदुक्तीः इति। एवञ्च तदुक्तीः इति तच्छब्दस्य बुद्धिस्थपरामर्शित्वात् बुद्धिस्थपरामर्शित्वात् नाम तेषाम् उक्तयः नाम तेषां त्रयाणां मुनीनां याः उक्तयः वर्तन्ते, तेषाम् उक्तीनां बुद्धौ तस्य समावेशः वर्तते। कस्य? अस्य ग्रन्थकर्तुः। अतः बुद्धिस्थपरामर्शित्वात् प्राचां नाम कौमुदीतः प्राक्तनाः प्राचीनवैयाकरणाः ये आसन्, प्रक्रियाकौमुदीकारादयः, प्रक्रियाकौमुदी प्रसादादिकृत पुनः पठामि। किं कथितवान्? एवञ्च
उक्तीः इति तच्छब्दस्य बुद्धिस्थपरामर्शित्वात् प्राचां प्रक्रियाकौमुदी प्रसादादिकृतां नाम तत्र प्राचां नाम प्राचीनानां वैयाकरणानां कीदृशाः ते प्राचीनाः इति चेत् प्रक्रियाकौमुदी प्रसादादिकृतां नाम प्रक्रियाकौमुदी अपि च कौमुदी अपि च प्रसादादयः ये ग्रन्थाः कृताः वर्तन्ते यैः एते सर्वे प्राचीनग्रन्थाः वर्तन्ते प्रक्रियाकौमुदी प्रक्रियाप्रसादः अतः तादृशानां ग्रन्थानां ये कर्तारः तेषाम् इत्यर्थः तेषाम् उक्तीः तिरस्कृत्य इति व्याख्यानं क्लिष्टत्वाद् उपेक्षितम् एवं खलु नाम तादृशं व्याख्यानं प्रकृते न कर्तव्यम् इति नाम ये प्राचीनाः वर्तन्ते प्रक्रियाकौमुदिकारादयः यैः प्रक्रियाकौमुदी इत्यादयः ग्रन्थाः ये निर्मिताः वर्तन्ते तेषां याः उक्तयः वर्तन्ते तेषाम् उक्तीनां तत्र तिरस्कारं कृत्वा इति एतादृशं व्याख्यानं यद् कैश्चित् क्रियते प्रकृते मङ्गलाचरणे तादृशं व्याख्यानं क्लिष्टत्वात् उपेक्षितं नाम तद्व्याख्यानं प्रकृते न स्वीकर्तव्यम् इति कुतः तत्र परिभाव्य इत्यस्मात् पदात् वस्तुतः तिरस्कारार्थः एव आयाति इति वक्तुं न शक्नुमः पर्युपसर्गपूर्वकभूधातुः तु तत्र भुवो अवकल्कने इति धातोः निर्देशबलात् अर्थनिर्देशबलात् चिन्तनार्थकपरः यः तु तिरस्कारार्थः तदर्थं घञ् अपि अपेक्षितः खलु न वा पर्युपसर्ग भू धातोः णिजन्तात् भूधातोः परौ भुवो वज्ञाने इत्यनेन घञ् इति प्रत्ययः तिरस्कारार्थे विधीयते मङ्गलाचरणे तु घञ् प्रत्ययः नास्ति तत्र तु पर्युपसर्गपूर्वक भावी इति णिजन्तात् धातोः क्त्वा प्रत्ययः विहितः वर्तते तस्य स्थाने ल्यपप्रत्ययः आगतः वर्तते अतः प्रकृते यदि तिरस्कारार्थः कथञ्चित् स्वीकर्तव्यः चेदपि धातूनाम् अनेकार्थत्वम् इत्याख्यं सिद्धान्तम् आदाय कथञ्चित् क्लेशेन अथवा गौरवचिन्तनपूर्वकं तत्र एतादृशः अर्थः कर्तव्यः स्यात् कः अर्थः यत् प्रकृते तिरस्कारार्थः वर्तते वस्तुतः साक्षात् तिरस्कारार्थः अत्र नोद्भवति इति कथयन्नस्ति इति नाम तादृशं व्याख्यानं तु उपेक्षितं तादृशं व्याख्यानम् अत्र न क्रियते अत्र चिन्तनार्थकपरं व्याख्यानम् एव क्रियते इत्यर्थः कथयति अनेन नाम तत्र मुनित्रयस्य कृते सः नमस्कारं कुर्वन् वर्तते तेषां च उक्तीनां सम्यक्तया चिन्तनं कृत्वा ग्रन्थस्य निर्माणं कुर्वन्नस्मि इति च कथयन् अस्ति अतः एतादृशवचनेन कथयति अग्रे अनेन स्वग्रन्थस्य मुनित्रयग्रन्थानुयायित्वं नाम मदीयः यः अयं ग्रन्थः वर्तते अयं ग्रन्थः त्रयाणां मुनीनां ग्रन्थानाम् अनुयायी ग्रन्थः वर्तते तेषां सिद्धान्तानाम् एव अत्र चिन्तनं कृत्वा व्याकरणस्य सिद्धान्ताः सरलीकृत्य मया उक्ताः वर्तन्ते इति अतः मम ग्रन्थः एषः त्रयाणां मुनीनां ग्रन्थानाम् अनुयायी ग्रन्थः वर्तते अतः स्वस्य ग्रन्थस्य मुनित्रयग्रन्थ अनुयायित्वम् अग्रे कथयति प्राचीनप्रक्रियाकौमुद्यादिग्रन्थानां तद्विरुद्धत्वं च सूचितम् अपि च प्राचीनप्रक्रियाकौमुद्यादयः ये ग्रन्थाः वर्तन्ते तेषां ग्रन्थानां तद्विरुद्धत्वं नाम ते ग्रन्थाः ये वर्तन्ते तेषां ग्रन्थानां विरुद्धग्रन्थः मदीयः एषः भवति कुतः यतः तत्र केचन यद्यपि सर्वात्मना तत्र विरोधः नास्ति परन्तु तत्र केचन सिद्धान्ताः ये सिद्धान्ताः मुनित्रय अभिप्रायात् बहिः सन्ति तादृशाः मुनित्रयाभिप्राययुक्ताः ये सिद्धान्ताः सन्ति ततः
नाम मुनित्रयाभिप्रायस्य परिधौ ये सिद्धान्ताः न भवन्ति तादृशाः अपि सिद्धान्ताः तेषु ग्रन्थेषु ये उक्ताः वर्तन्ते, ते ग्रन्थाः अत्र मया ते विचाराः अत्र मया मदीये सिद्धान्तकौमुदी इत्याख्यग्रन्थे न कृताः वर्तन्ते, अथवा तत्र तत्र तेषां विचाराणां परोक्षत्वेन विरोधः अथवा खण्डनादिकमपि मया अस्मिन् ग्रन्थे कृतं वर्तते, परन्तु अनुचितं कुत्रापि नास्ति। मुनित्रयस्य सिद्धान्तम् आदाय एव प्रकृते प्राचीनप्रक्रियाकौमुद्यादयः ये ग्रन्थाः वर्तन्ते तेषां विरुद्धत्वं तत्र तत्र स्थले एव ज्ञातव्यं, सर्वात्मना तु विरोधः नास्ति इति मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च, नाम केवलं मुनित्रयस्य तत्र याः युक्तयः भवन्ति ताः युक्तयः एव मम कृते प्रमाणभूताः वर्तन्ते, तत्रैव मया सम्यक् चिन्तनं कृत्वा मदीयस्य अस्य ग्रन्थस्य निर्माणं कृतं वर्तते। अतः मदीयः अयं ग्रन्थः मुनित्रयग्रन्थानाम् अनुयायित्वं भजते, प्राचीनप्रक्रियाकौमुद्यादीनां तु अनुयायित्वम् अस्य नास्ति, तेषां ग्रन्थानां तु विरुद्धत्वम् एव वर्तते इति कथयन्नस्ति अत्र व्याख्याता, भावम् इतोपि स्पष्टीकुर्वन् इति। तिरस्कृत्य इति एतादृशः अर्थः तु नास्ति, यतः तेषु ग्रन्थेषु यत् सम्यक् उक्तं वर्तते प्रक्रियाकौमुद्यादिग्रन्थेषु, तेषु ग्रन्थेषु विद्यमानं सर्वं यद् उत्तमम् अस्ति, मुनित्रयसम्मतम् अस्ति, तस्य कृते को वा तद्विरुद्धम् अस्ति इति वक्तुं शक्नोति, सर्वैः अपि अङ्गीक्रियते। कथयति तच्च प्रौढमनोरमायां स्वयमेव मूलकृता प्रपञ्चितमेव इति। प्रौढमनोरमा इति कश्चन ग्रन्थः वैयाकरणसिद्धान्तकौमुद्याः व्याख्यानग्रन्थः। कः तस्य कर्ता इति चेत् भट्टोजिदीक्षितः एव कर्ता। भट्टोजिदीक्षितः प्रौढमनोरमा इति नाम्ना सिद्धान्तकौमुद्याः प्रौढां व्याख्याम् एकां लिखितवान्, तत्र सः एतम् आशयं स्वयमेव प्रकटितवान् अस्ति। नाम सर्वात्मना तिरस्कारः नास्ति, परन्तु तेषां प्रक्रियाकौमुद्यादिग्रन्थानाम् अनुयायित्वम् अपि अस्य ग्रन्थस्य नास्ति। मदीयस्य सिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अनुयायित्वं तु केवलस्य तत्र मुनित्रयप्रणीतग्रन्थत्रयस्य एव वर्तते इति। एवं खलु? एवञ्च एतावता तत्र मङ्गलश्लोकस्य व्याख्या ग्रन्थकारेण कृता वर्तते। वयं जानीमः अथवा अस्माभिः कदाचित् श्रुतमपि स्यात्, मङ्गलं त्रिविधं भवति, नमस्कारात्मकं, वस्तुनिर्देशात्मकम्, आशीर्वादात्मकं च। यस्मिन् मङ्गले नमस्कारक्रिया क्रियते, आदर्शपुरुषाय वा आदर्शाय ऋषये वा अथवा ईश्वरं वा वयं तत्र नमस्कुर्मः यदि, तर्हि तन्मङ्गलं नमस्कारात्मकं भवति। यत्र कस्यचित् यस्मिन् मङ्गले कस्यचित् वस्तुविशेषस्य एव निर्दर्शनं कृतं वर्तते, वस्तुविशेषस्य एव निर्देशः कृतः भवति, तन्मङ्गलं वस्तुनिर्देशात्मकं भवति। बहुषु ग्रन्थेषु वयं द्रष्टुं शक्नुमः तादृशानि मङ्गलानि। क्वचित् आशीर्वादः कृतः भवति, अतः आशीर्वादार्थे अपि क्वचित् मङ्गलं कृतं भवति। प्रकृते यद् मङ्गलं वर्तते अस्माकं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते, तन्मङ्गलं नमस्कारात्मकं मङ्गलम् अस्ति। यतः मुनित्रयं नमस्कृत्य इति नमस्कारक्रिया या वर्तते, सा नमस्कारक्रिया आदावेव अत्र उक्ता वर्तते। अतः एतावत्पर्यन्तं मङ्गलश्लोकस्य तत्र विचारः ग्रन्थकारेण व्याख्यातृग्रन्थकारेण कृतः, व्याख्यात्रा कृतः। अस्तु, अग्रे इदानीं तत्तद्ग्रन्थस्य अनुबन्धचतुष्टयं भवति। चत्वाराः अनुबन्धाः भवन्ति, तेऽपि अवश्यं ग्रन्थस्य पठनात् पूर्वं ज्ञातव्याः भवन्ति। यदि ते चत्वारः अनुबन्धाः न ज्ञाताः भवन्ति तर्हि सुतरां ग्रन्थस्य अध्ययनस्य प्रयोजनमेव नास्ति।
अतः तद्विषये इदानीम् अग्रे चर्चा करिष्यते। सर्वस्यापि ग्रन्थस्य यः कोऽपि ग्रन्थः एतावत्पर्यन्तं भवतु, नाम संस्कृतवाङ्मये अथवा आधुनिकः वा कश्चन ग्रन्थः भवतु, तस्य ग्रन्थस्य तत्र अध्ययनात् पूर्वम् अनुबन्धचतुष्टयस्य चर्चा अत्यावश्यकी भवति। अनुबन्धचतुष्टयं सर्वेण अपि ग्रन्थेन सह सम्बध्यते। तत् किम् अस्ति तत् सर्वम् इदानीम् आचर्येण एव अत्र स्फुटीकरिष्यते। व्याख्यात्रा कथयति, वैयाकरणसिद्धान्तकौमुदी इत्यन्वर्थसंज्ञया वैयाकरणसिद्धान्ताः प्रतिपाद्यत्वेन विषयाः इति। अहम् अत्र भवतां कृते एकां पङ्क्तिं स्मारयितुम् इच्छामि। आरम्भे गच्छन्तु। बालमनोरमव्याख्यायाः प्रथमे त्रयः श्लोकाः वर्तन्ते खलु। स जयति इति द्वितीयः, अस्तु नमः पाणिनये तृतीयः, व्याख्याता बहुभिः, तदनन्तरम् ओं मङ्गलादिनि मङ्गलमध्यानि मङ्गलान्तानि। ततः द्वित्राः पङ्क्तिः अग्रे विहाय आगच्छन्तु। मुनित्रयमिति श्लोकेन इतः पूर्वं पश्यन्तु। तत्र उक्तवान् किं, विषयप्रयोजनसम्बन्धाधिकारिणश्च सूचयन्। एते चत्वारः अनुबन्धाः भवन्ति। विषयः नाम ग्रन्थे कः विषयः अस्ति, कः विषयः अस्माभिः पठनीयः वर्तते। अग्रे प्रयोजनम्, अनेन पठनेन किं प्रयोजनम्, एवं खलु। अग्रे सम्बन्धः, कः सम्बन्धः प्रकृते वर्तते, केषां विषयाणां मिथः सम्बन्धः वर्तते। अग्रे च अधिकारी, अस्य ग्रन्थस्य पठनाय अधिकारी कः वर्तते। एते चत्वारः अनुबन्धाः निश्चयेन ज्ञातव्यः। अन्यथा ग्रन्थे कः विषयः, मया किं पठनीयम् अस्ति, कस्य चिन्तनम् अग्रे कर्तव्यमस्ति इत्येव न ज्ञायते। अतः विषयः, प्रयोजनं, सम्बन्धः, अधिकारी इति अनुबन्धचतुष्टयस्य विषये इदानीम् अग्रे चर्चा अस्ति क्रियमाणा। किं कथयति, पुनः अग्रे आगच्छन्तु, यतः व्याख्या अग्रे आरब्धा आसीत्। वैयाकरणसिद्धान्तकौमुदी इति अन्वर्थसंज्ञया वैयाकरणसिद्धान्ताः प्रतिपाद्यत्वेन विषयाः। प्रथमः अनुबन्धः अत्र उक्तः विषयः इति। अनुबध्यते नियमेषु स्थाप्यते ग्रन्थः यैः ते भवन्ति अनुबन्धाः। तेषु प्रथमः विषयः अस्ति। कथयति, नाम वैयाकरणसिद्धान्तकौमुदी इति या संज्ञा वर्तते, नाम संज्ञा नाम नाम इति यन्नाम वर्तते, तन्नाम सा संज्ञा वैयाकरणसिद्धान्तकौमुदी इति संज्ञा अन्वर्थसंज्ञा वर्तते। अन्वर्थसंज्ञा नाम तस्याः संज्ञायाः कश्चन एकः अर्थः भवति। नाम सा संज्ञा तस्यां संज्ञायां ये शब्दाः पठिताः भवन्ति तेषां शब्दानाम् अर्थम् अनुसरति सा संज्ञा। यथा वैयाकरणसिद्धान्तकौमुदी इति अस्ति काचित् संज्ञा, एवं किल। अतः एषा संज्ञा या वर्तते सा संज्ञा अन्वर्थसंज्ञा वर्तते। नाम अस्यां कश्चन अर्थः अन्तः वर्तते। स च अर्थः अस्माभिः दृष्टः एव। व्याकरणं किं भवति, व्याकरणं यः अधीते अथवा वेत्ति अर्थात् जानाति सः वैयाकरणः भवति। वैयाकरणानां सिद्धान्तः वैयाकरणसिद्धान्ताः भवन्ति। वैयाकरणसिद्धान्तानां कौमुदी एषा वैयाकरणसिद्धान्तकौमुदी अस्ति, एवं खलु। अतः वैयाकरणसिद्धान्तकौमुदी इति अन्वर्थसंज्ञया वैयाकरणसिद्धान्ताः प्रतिपाद्येन विषयाः भवन्ति। नाम अत्र विषयः कः वर्तते, अस्माभिः कः विषयः अग्रे पठनीयः वर्तते इति चेत् तत्र वैयाकरणानां ये सिद्धान्ताः सन्ति ते सिद्धान्ताः अत्र अस्माभिः चर्च्यन्ते। अतः अत्र अस्य ग्रन्थस्य विषयः कः इति चेत् वैयाकरणानां सिद्धान्ताः अस्य ग्रन्थस्य विषयः भवति। अग्रिमम् अनुबन्धं चर्चयामः। द्वितीयः अनुबन्धः भवति प्रयोजनं।
अस्य ग्रन्थस्य प्रयोजनं किम् अस्ति? पाणिन्यादिभिः ऋषिभिः पूर्वमेव समग्रम् अखिलं व्याकरणं चर्चितं वर्तते। किमस्य तत्र ग्रन्थस्य प्रयोजनम् इति चेत् तत् कथयति अग्रे किम् अनायासेन तदवगमः प्रयोजनम् इति। अनायासेन नाम आयासं विनैव, अर्थात् क्लेशं विनैव तत्र तदवगमः, तच्छब्देन अत्र वैयाकरणसिद्धान्ताः गृह्यन्ते। नाम तेषाम् अवगमः, तेषां केषां वैयाकरणसिद्धान्तानाम् अवगमः अनायासेन एव भवति इति अस्य ग्रन्थस्य प्रयोजनं वर्तते। ग्रन्थकारस्य सा शैली वर्तते। ग्रन्थकारेण तथा अत्र विषयः उपनिबद्धः वर्तते यत् तत्र भाष्यादीनां पाणिनेः सूत्राणां वार्तिकानां भाष्यादीनां च सिद्धान्तानाम् अत्र अनायासेन सरलतया एव अवगमनं भवति इति। समीचीनम् इति द्वितीयः अनुबन्धः प्रयोजनं। तृतीयः अनुबन्धः भवति सम्बन्धः। तद्विषये अग्रे कथयति पश्यन्तु। तस्य ग्रन्थस्य च जन्यजनकभावः सम्बन्धः इति। तस्य ग्रन्थस्य च जन्यजनकभावः सम्बन्धः वर्तते। तस्य कस्य? यः अनायासेन अवगमः वर्तते तस्य, अपि च ग्रन्थस्य च। यः अयं ग्रन्थः वर्तते तस्य इत्यनेन शब्देन पङ्क्तौ तस्य इति यः शब्दः वर्तते तेन कः ग्राह्यः? प्रयोजनं ग्राह्यं। प्रयोजनं किं? तदवगमः। तदवगमः कः? तेषाम् अवगमः। तेषां नाम केषां? वैयाकरणसिद्धान्तानाम् अवगमः। अतः तस्य अवगमस्य ग्रन्थस्य च जन्यजनकभावसम्बन्धः वर्तते। एवं खलु? अर्थात् जन्यः कः वर्तते अत्र? अवगमः। वैयाकरणसिद्धान्तावगमः जन्यः वर्तते। जनकः कः वर्तते? ग्रन्थः जनकः वर्तते। अतः जन्यजनकभावसम्बन्धः स च सम्बन्धः कयोः मध्ये? ग्रन्थयोः मध्ये। अवगमः जन्यः, ग्रन्थः जनकः, अयञ्च अत्र सम्बन्धः भवति। अतः तृतीयः अनुबन्धः प्रकृते एषः वैयाकरणसिद्धान्तावगमः अपि च ग्रन्थः, अनयोः मध्ये विद्यमानः जन्यजनकभावाख्यः सम्बन्धः अत्र भवति। सम्बन्धः, अयं सम्बन्धः एव अत्र सम्बन्धः वर्तते। जन्यजनकभावाख्यः सम्बन्धः अत्र वर्तते। अयञ्च सम्बन्धः प्रकृते तृतीयः अनुबन्धः भवति। समीचीनम्। इदानीम् अन्तिमः चतुर्थः च अनुबन्धः कथ्यते। किं कथयन् अस्ति चेत् पश्यन्तु। नाम अधिकारी कः? अस्माभिः विषयः ज्ञातः, ग्रन्थस्य कः विषयः वर्तते, ग्रन्थस्य प्रयोजनं किं वर्तते तज्ज्ञातं, तत्र सम्बन्धः प्रकृते कः वर्तते सः ज्ञातः। इदानीम् अधिकारी कः वर्तते इति चेत् तत् कथयति अग्रे। वैयाकरणसिद्धान्तजिज्ञासुः अधिकारी इति। यः वैयाकरणानां सिद्धान्तानां जिज्ञासामावहति स एव प्रकृते अधिकारी भवति। अन्यथा अन्यः अधिकारी नास्ति। यः जिज्ञासुः नास्ति सः वैयाकरणानां सः अस्य ग्रन्थस्य पठनस्य अधिकारी नास्ति। जिज्ञासा अस्ति चेत् निश्चयेन एव सर्वोऽपि सिद्धान्तः सरलो वा ईषत् असरलो वा यः कोऽपि कीदृशोऽपि वा सिद्धान्तः भवतु नाम सर्वस्यापि सिद्धान्तस्य अवगमनं प्रकृते वर्तते यदि कश्चन जिज्ञासुः अत्र ग्रन्थाध्ययने प्रवृत्तः वर्तते। समीचीनम्। अत्र च सत्यं यद्यपि एतावता एव पर्याप्तं। यः जिज्ञासुः वर्तते सः एव वस्तुतः अधिकारी। परन्तु अस्मिन् परिवेशे यस्मिन् परिवेशे वयं स्मः, यस्मिन् काले वयं स्मः, तस्मिन् काले इतोपि अधिकारित्वविषये अहं स्वपक्षात् वदन् अस्मि। अत्र नास्ति सः विषयः, ग्रन्थे नास्ति। सः विषयः पूर्वम् आरम्भे अपि उक्तः, किञ्चिदिव उक्तः, अत्रापि विस्तरेण उच्यते मया अधुना।
नाम वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य अध्ययनाय न्यूनातिन्यूनं लघुसिद्धान्तकौमुद्याम् अस्माकं प्रवृत्तिः निश्चयेन स्यात् एव। अस्तु, सः ग्रन्थः नाधीतश्चेदपि न्यूनातिन्यूनम् अस्माकं संस्कृतभाषायां वाक्यरचना, पदपरिचयः, वाक्यनिर्माणं, विशेष्यविशेषणभावस्य ज्ञानं, पदप्रकृतेः प्रकृतिप्रत्ययोः सामान्यतया ज्ञानं, किञ्चित् धातुरूपाणां परिचयः, केषाञ्चन शब्दरूपाणां परिचयः, केषाञ्चन सामान्येन तद्धितान्तानां कृदन्तानां च सामान्यः परिचयः, समासानां सामान्यः परिचयः, कारकाणां सामान्यः परिचयः, सन्धीनां विशेषेण तत्र सामान्यः परिचयः अपेक्षितः भवति। विशेषेण सामान्यम् इति किमर्थं वदामि, नाम सामान्यः एव भवतु परन्तु अवश्यं भवतु इति। अपि च किञ्चित् लिङ्गव्यवस्था, शब्दानां लिङ्गव्यवस्था, नाम कोशादिकं दृष्ट्वा वा सः ज्ञातुं शक्नुयात् यथा, तथा किञ्चित् शब्दानां तत्तच्छब्दानां लिङ्गव्यवस्था, तत्तच्छब्दानां स्वरूपव्यवस्था च अस्माकं बुद्धौ भवतु, यदि लघुसिद्धान्तकौमुदीग्रन्थः न पठितः वर्तते। सुतरां संस्कृतभाषा ज्ञानशून्यजनः तु अत्र अस्य ग्रन्थस्य अध्ययने अनधिकारी इत्येव वक्तव्यं। परन्तु यदि लघुकौमुदीग्रन्थः पठितः अस्ति तर्हि तु निश्चयेन अत्र एतां व्याख्यामपि अवगन्तुं शक्नोति, क्लेशः एव नास्ति। बालमनोरमा व्याख्याम् आदाय सः अत्र सिद्धान्तानां स्पष्टीकरणं कर्तुं शक्नोति, पठितुं शक्नोति पाठं श्रुत्वा। परन्तु यदि आधारः तावान् नास्ति तर्हि तु अग्रे अत्र निश्चयेन एव विषयः क्लेशाय कल्पते। भवतु, तथापि यदि जिज्ञासा अस्ति तर्हि एते ये विषयाः मया अधुना उक्ताः, नाम लघुकौमुदी पठिता भवतु अथवा बेसिक् तत्र आधारभूतं ज्ञानं भवतु अस्माभिः, तत्र यदि न्यूनता अस्ति तथापि यदि तस्य चेतसि दृढा श्रद्धा, सुदृढा निष्ठा च यदि वर्तते तर्हि सः निश्चयेन तत्र स्वजिज्ञासाबलादेव अस्य ग्रन्थस्य व्याख्यापूर्वकमपि तत्र ज्ञानप्राप्तिं कर्तुं शक्नोति। समीचीनम्। एवञ्च जिज्ञासुः अधिकारी भवति इति अत्र उक्तं। ततः परम् अग्रे किं कथयति तत् पश्यामः। व्याख्याता कथयति, ग्रन्थे प्रवेशं कारयन् अस्ति। अथ वैयाकरणसिद्धान्तान् निरूपयिष्यन् व्याकरणशास्त्रस्य मूलभूतानि 14 सूत्राणि पठति। समीचीनं। नाम अथ तत्र आरम्भार्थे अपि उपयुज्यते। नाम वैयाकरणसिद्धान्तान् निरूपयिष्यन्, नाम वैयाकरणानां सन्ति ये सिद्धान्ताः, तेषां सिद्धान्तानां निरूपणं कुर्वन् व्याकरणशास्त्रस्य यानि मूलभूतानि सूत्राणि वर्तन्ते 14 सूत्राणि, तानि सूत्राणि पठन् अस्ति। अपि च अस्तु, सूत्राणि वयमपि पठिष्यामः, परन्तु सूत्राणां पठनेन पूर्वं पश्यन्तु भवन्तः, ग्रन्थे आरम्भे किम् उक्तम्, अथ संज्ञाप्रकरणम् इत्युक्तं। तत्रापि अथ शब्दः इति मङ्गलार्थकोऽपि भवति, मङ्गलं तु विशेषणपूर्वमपि कृतं वर्तते, आरम्भादिष्वर्थेषु अपि भवति। यं कमपि अथ शब्दस्य सङ्गतं युक्तियुक्तं चार्थं वयमादाय अत्र अर्थकरणं कर्तुं शक्नुमः। अस्तु, संज्ञाप्रकरणम् इत्युच्यते। समीचीनं। तर्हि तत्र का नाम संज्ञा इत्यस्मिन् विषये अपि किञ्चित् अस्माभिः अत्र लाघवेन चिन्तनं क्रियते। तत्र सम्यक् ज्ञायते अनया इति संज्ञा। नाम कस्यचित् पदार्थस्य अथवा कस्यचित् विषयस्य सम्यक्तया ज्ञानं
येन शब्दस्वरूपेण क्रियते तच्छब्दस्वरूपं संज्ञा इत्युच्यते। एवं किल? अतः तत्र अस्मिन् प्रकरणे संज्ञासूत्राणि, संज्ञाविधायकानि सूत्राणि अग्रे पठिष्यन्ते। तानि सूत्राणि यथा यथा आगमिष्यन्ति तथा तथा तेषां सूत्राणां विस्तरेण परिचयस्तु प्राप्स्यते एव। पुनश्च सूत्राणां विषये अपि अस्माभिः किञ्चित् अत्र ज्ञातव्यं भवति। सूत्रलक्षणं किम् अस्ति, सूत्राणि कति विधानि भवन्ति इति सर्वं यदा वयं सूत्राणाम् आरम्भं करिष्यामः तदापि विस्तरेण ज्ञास्यामः। अत्रापि सद्यः चर्चा आरब्धा वर्तते इति कृत्वा तत्र किमुक्तं पश्यन्तु, मूलभूतानि 14 सूत्राणि पठति। तर्हि सूत्राणि पठति इति उक्तं खलु, तर्हि किं नाम सूत्रम् इत्येव आदौ तु तत्र जिज्ञासा भवति खलु। तर्हि सम्यक् ज्ञायते अनया इति संज्ञा इति तु अस्माभिः ज्ञातमेव। तत्र अस्मिन् प्रकरणे वयं कानिचन विशिष्टानि संज्ञाविधायकानि सूत्राणि पठिष्यामः। पाणिनीय अष्टाध्याय्यां विद्यमानानि सर्वाणि अपि संज्ञाविधायकानि सूत्राणि तु अत्र न पठिष्यन्ते, परन्तु व्याकरणशास्त्रे प्रवेशार्थं वैयाकरणानां ये सिद्धान्ताः सन्ति तेषां सिद्धान्तानां परिज्ञानार्थम् आधारभूतं यज्ञानं वर्तते तस्य आधारभूतस्य ज्ञानस्य सम्प्राप्त्यर्थम् अथवा व्याकरणशास्त्रे प्रवेशाय अतीव मुख्यानि संज्ञासूत्राणि अस्मिन् प्रकरणे उपात्तानि सन्ति, नाम पठितानि सन्ति। तत्र संज्ञासूत्रं यद्वर्तते तस्य विषये किञ्चन लक्षणम् उच्यते विद्वद्भिः। सूत्रलक्षणम् इत्थम् एकया कारिकया निबद्धं भवति, अत्र व्याख्यायां नास्ति। भवन्तः अन्यान् ग्रन्थान् दृष्ट्वा अपि तद् ज्ञातुं शक्नुमः। विद्वद्भिः तद् लक्षणं कृतं वर्तते। अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभमनवद्यञ्च सूत्रं सूत्रविदो विदुः इति। सूत्रम् अल्पाक्षरं भवति, नाम बहु विस्तरेण न सूत्रम् उच्यते, नाम तत्र व्याख्यात्मकशैल्या सूत्रं न भवति। न्यूनानि एव तत्र पदानि वा अथवा न्यूनाः एव तत्र वर्णाः भवन्ति। अल्पाक्षरम् असन्दिग्धञ्च, अल्पाक्षरमसन्दिग्धम् इति प्रथमः पादः अस्ति अस्य सूत्रलक्षणपरकस्य श्लोकस्य। असन्दिग्धं भवति नाम तत्र सन्देहावसरः न भवति, स्पष्टतया स्फुटतया तद् लिखितं भवति। केन? सूत्रस्य रचयित्रा। सारवद्विश्वतो मुखम्, अपि च तत्र महतः अपि विषयस्य सारवत् ग्रहणं कारयति। तस्मिन् सः तस्य स्वरूपं लघीयः एव भवति, लघु एव स्वरूपं भवति, परन्तु तस्मिन् कश्चन महतः विषयस्य सारः सन्निहितः भवति, तादृशं भवति सूत्रम्। अस्तोभम् अनवद्यञ्च नाम तस्य सूत्रस्य प्रामाण्यं भवति। अस्तोभं नाम तस्य तथा प्रामाण्यं भवति, तस्य केनापि तत्र विरोधः वा अथवा तस्य अनार्षत्वं वा केनापि प्रतिपादयितुं न शक्यते। तथा तद् विचिन्त्य लिखितं भवति। महतः विचारात् परं तत्र चिन्तनं कृतं भवति। नाम स्तोभं नाम क्षुण्णं न भवति। तत् क्षुण्णं नाम अर्थविशेषेण राहित्यं वा अथवा तस्य खण्डितत्वं वा तादृशं न भवति, तद् अस्तोभं भवति। अपि च अनवद्यं नाम अनिन्द्यं। कुतः? तत्र तावती प्रामाण्यता भवति। तथा विचिन्त्य ऋषिणा सर्वेषामपि
अध्येतॄणां वा अथवा अनधेतॄणां वा सर्वेषामपि अवधानं कृत्वा सूत्रकारः तद्वचनं सर्वेषामपि उपकाराय लिखति। अतः तादृशं लघुस्वरूपयुक्तं यद्भवति पदरूपम् अथवा तादृशानि पदानि येषां समुदायः तत् सूत्रम् इत्युच्यते। सूत्रम् एकपदात्मकमपि भवति, द्विपदात्मकं, त्रिपदात्मकं, तत्पदात्मकं, चतुष्पदात्मकं, दशपदात्मकमपि भवति। लघुसूत्रमपि भवति, दीर्घतमं सूत्रमपि भवति। अष्टाध्याय्यां लघुतमं सूत्रं भवति अन् इति। दीर्घतमं सूत्रं वर्तते पञ्चमाध्याये अचतुरविचतुरसुचतुरपुंसधेन् इति अचतुरसुचतुरपुंसधेन्वनडुहर्क्सामवाङ्मनसाक्षिभ्रोदार्गवोर्वष्ठीव पदष्ठीव नक्तन्दिवारात्रिन्दिवाहरदिवसरजसनिश्चयसपुरुषायुषद्व्यायुषत्र्यायुषर्गजा जुषजातोमहोक्षवृद्धोक्षप्रश्नगोष्ठश्वाहा। एवं रीत्या एकं दीर्घतमं सूत्रम् अस्ति। अतः सर्वविधानि सूत्राणि अत्र वर्तन्ते। पुनः सूत्राणां वैविध्यमपि वर्तते। सूत्राणि कति विधानि भवन्ति इत्यपि अस्ति। सद्यः प्रकरणस्य आरम्भः जायमानः वर्तते। सूत्राणि वयं पठन्तः स्मः। व्याख्यात्रापि किमुक्तं नाम तत्र मूलभूतानि 14 सूत्राणि पठति। अतः सूत्रं नाम किम् इति अस्माभिः तत्र अवश्यं ज्ञातव्यं। समीचीनम्। एवमेव पाणिनेः यावतीम् अपि सामग्रीं वयं पश्यामः तावती सा सामग्री सूत्ररूपेणैव वर्तते। तस्य शिक्षा भवतु, तस्य धातुपाठः भवतु, गणपाठः भवतु, अष्टाध्यायीपाठः भवतु, पाणिनिलिङ्गानुशासनं वा भवतु, सर्वाणि अपि इमानि सूत्राणि तत्र सर्वाणि अपि इमानि तस्य वचनानि सूत्ररूपेण एव पठितानि वर्तन्ते। ततः वयं वार्तिकं पठिष्यामः। वार्तिकं यत्र आगमिष्यति तत्रैव वार्तिकलक्षणमपि वदिष्यामः। महाभाष्यस्यापि अत्र विचाराः भविष्यन्ति अस्मिन् ग्रन्थे। अतः महाभाष्यस्य विचारः यत्र आरप्स्यते तत्र गत्वा तस्मिन् समये वयं महाभाष्यस्य लक्षणमपि द्रक्ष्यामः। तद्विषये अपि चर्चां करिष्यामः। सद्यः तु अद्य अस्माभिः सूत्रलक्षणम् उक्तम्। इदानीं सूत्राणि कति विधानि भवन्ति इत्यस्मिन् विषये अपि अस्माभिः तत्र सामान्येन चर्चा कर्तव्या वर्तते। सूत्राणि षड्विधानि भवन्ति। अद्य तावत् तेषां षण्णां प्रकारकाणां केवलं नाम परिचयत्वेनैव अत्र उल्लेखः क्रियते। यत्र यत्र तानि सूत्राणि आगमिष्यन्ति तत्र तत्र तेषां सूत्राणां वयं लक्षणमपि कथयिष्यामः। षड्विधानां सूत्राणां विषये अपि काचित् कारिका वर्तते प्रसिद्धा। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणं। संज्ञासूत्रं भवति, संज्ञासूत्राणि अस्मिन् शास्त्रे वर्तन्ते। कानिचन सूत्राणि परिभाषासूत्राणि भवन्ति, कानिचन सूत्राणि विधिसूत्राणि भवन्ति, कानिचन सूत्राणि नियमसूत्राणि भवन्ति, कानिचन सूत्राणि अतिदेशसूत्राणि भवन्ति, कानिचन सूत्राणि च अधिकारसूत्राणि भवन्ति। एवञ्च षड्विधानि सूत्राणि भवन्ति। तानि सूत्राणि यथा यथा अग्रे आगमिष्यन्ति, यत्र संज्ञासूत्रम् आगमिष्यति तत्र वयं संज्ञासूत्रस्य किं लक्षणं तत्र कथयिष्यामः। एवं यत्र परिभाषासूत्रम् आगमिष्यति तत्र परिभाषा का नाम परिभाषासूत्रं नाम किं तत्तत्रैव पठिष्यते। एवमेव अन्यानि अपि सर्वाणि अपि सूत्राणि यथा यथा ग्रन्थे आगमिष्यन्ति तथा तथा वयं तत्र अर्थविस्तारपूर्वकं चर्चां करिष्यामः। भवतु नाम। तर्हि सद्यः अस्माभिः सूत्रलक्षणं ज्ञातं। सूत्रलक्षणानन्तरं च तत्र सूत्रवैविध्यम् अपि अस्माभिः पठितम्। तर्हि अथ संज्ञाप्रकरणं नाम इदं प्रकरणं संज्ञाम् आदाय अथवा संज्ञासूत्राणि आदाय इदं प्रकरणम् अग्रे पठ्यमानं वर्तते अस्माभिः। अतः इदं प्रकरणं संज्ञाप्रकरणं भवति इति। तर्हि कथयति 14 सूत्राणि पठति। तानि सूत्राणि कथं वर्तन्ते एकवारं पाठं कुर्मः। अय्युण् ऋ एयोङ् अय्यौच् हयवरट् लण्
ञमगणनं झभिं घढ धष जब गड दश खा फा छा ठा था चटतौ कपै शशसर् हल् इति इमानि सूत्राणि भवन्ति, 14 सूत्राणि। समीचीनम्। अस्तु, अग्रे किं कथयति? व्याख्यातुः अनुसारमेव अस्माभिः अग्रे गन्तव्यं वर्तते इति अपि अस्माभिः पूर्वम् उक्तमेव वर्तते। यतः एतं ग्रन्थं वयं बालमनोरमव्याख्यां पुरस्कृत्य पठन्तः स्मः। अस्तु, किं कथयति? ननु इमानि सूत्राणि मुनित्रयग्रन्थबहिर्भूतत्वात् अप्रमाणम् इत्यत आह। नाम इमानि यानि सूत्राणि वर्तन्ते तानि सूत्राणि मुनित्रयस्य ये ग्रन्थाः वर्तन्ते तेषु ग्रन्थेषु इमानि न पठितानि वर्तन्ते, ततः बहिः एव इमानि दृश्यन्ते। अतः इमानि सूत्राणि प्रमाणं न भवितुम् अर्हन्ति इत्यतः कथयति। किं कथयति? इति माहेश्वराणि सूत्राणि, मूले उक्तं पश्यन्तु उपरि, इति माहेश्वराणि सूत्राणि, नाम इमानि सूत्राणि माहेश्वराणि सूत्राणि वर्तन्ते इति। अस्तु, माहेश्वराणि इत्यस्य शब्दस्य कः अर्थः इति चेत् अग्रे कथयति। महेश्वरात् आगतानि माहेश्वराणि कथयति। तत आगतः इत्यण् एवं खलु। तत्र महेश्वर इत्यस्मात् शब्दात् ततः आगतः अथवा ततः आगतानि इमानि इत्यस्मिन् अर्थे अण् प्रत्ययः भवति। तं वयं तत्सूत्रं तत आगतः इति सूत्रम् अपि च तेन विधीयमानम् अण् प्रत्ययमपि विस्तरेण वयं तद्धितप्रकरणे पठिष्यामः। प्रकृते तु अर्थः ज्ञातव्यः अस्ति अस्माभिः इति कृत्वा सामान्येन एषः विषयः अस्ति उच्यमानः। अतः ततः आगतानि नाम महेश्वर, कुतः आगतानि? महेश्वरात् आगतानि। तर्हि महेश्वरशब्दात् अण् प्रत्ययः क्रियते। महेश्वर अण् इति अवस्थायां तत्र महेश्वर इति शब्दस्य यः म वर्णः अस्ति तस्मिन् यः अकारः वर्तते, म वर्णात् परः यः अवर्णः अस्ति तस्य स्थाने आ इति वृद्धिवर्णः भवति। तद्धितेष्वचामादेः इति तदर्थम् एकं सूत्रम् अस्ति, तदपि अग्रे पठिष्यते। अण् यः अस्ति तस्य अ एव शेषः भवति, णकारः तु न तिष्ठति, सः गच्छति, तस्य परिगणनं न भवति। किमर्थं न भवति तद् अपि अस्माभिः ज्ञास्यते। सामान्येन तस्य इतु संज्ञा भवति, अतः सः गच्छति इति बुद्धौ स्थापनीयम्। अतः किं जातं तर्हि का स्थितिः जाता? माहेश्वर अ। माहेश्वर इत्यत्र र इत्यत्र रेफात् परः यः अकारः अस्ति तस्यापि लोपः भवति। केन सूत्रेण भवति इति चेत् यस्येति च इति एकं सूत्रं भवति। तत् सूत्रम् अस्माभिः तदपि अग्रिमेषु प्रकरणेषु एव पठिष्यते। अतः माहेश्वर अ मेलनेन माहेश्वर इति मूलशब्दः भवति। तस्य प्रथमाविभक्तेः बहुवचने नपुंसकलिङ्गे माहेश्वराणि इति रूपं भवति। कुतः? यतः सूत्राणि इति विशेष्यपदं वर्तते। सूत्राणि इति विशेष्यपदस्य विशेषणपदं भवति माहेश्वराणि इति। अतः विशेष्यस्य यल्लिङ्गं यद्वचनं या च विभक्तिः भवति तदेव लिङ्गं तदेव वचनं सैव च विभक्तिः विशेषणस्य अपि भवति इति वयं जानीमः। अतः सूत्राणि इति नपुंसकलिङ्गे अस्ति इति कृत्वा माहेश्वराणि इति पदमपि नपुंसकलिङ्गे एव भवति। कथयति अग्रे, महेश्वरात् अधिगतानि इति यावत्, नाम इमानि सूत्राणि महेश्वरात् अधिगतानि वर्तन्ते इति तत्र अर्थः ज्ञातव्यः। कस्य? माहेश्वराणि इत्यस्य। अत्र प्रामाण्यं दर्शयति। किं दर्शयति? अग्रे कथयति। तदुक्तं पाणिनीयशिष्यप्रणीतशिक्षायां। पाणिनेः कश्चन शिष्यः अभूत्, सः शिष्यः पाणिनीयां शिक्षां रचितवान्। तस्यां पाणिनीयशिक्षायां
तत्र श्लोकः रचितः। कथं श्लोकः वर्तते? येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति। नाम येन पाणिनिना इत्यर्थः। अक्षरसमाम्नायम् एतेषां तत्र प्रत्याहारसूत्राणि यानि वर्तन्ते अय्युणऋगे अय्यो इत्यादीनि, एतेषां नामान्तरं भवति अक्षरसमाम्नायम् इति। अतः अक्षरसमाम्नायम् अधिगम्य नाम अवगत्य ज्ञात्वा महेश्वर कस्मात् अधिगम्य इति चेत् महेश्वरात् अधिगत्य पाणिनिः ऋषिः महेश्वरात् एतद् अक्षरसमाम्नायम् अधिगतवान्। तस्मात् अधिगत्य नाम सम्प्राप्य कृत्स्नं व्याकरणं प्रोक्तं येन पाणिनिना कृत्स्नं नाम समग्रम् अपि व्याकरणं प्रोक्तं येन तस्मै पाणिनये नमः। तस्य पाणिनये ऋषये नमस्कारः, नमः भवतु इति तत्र पाणिनीयशिक्षायां पाणिनेः शिष्येण केनचित् इत्थं लिखितं वर्तते। समीचीनम्। अग्रे कथयति, एतत् चतुर्दशसूत्रव्याख्यायां नन्दिकेश्वरकृतायां काशिकायामप्युक्तम् इति। नन्दिकेश्वरकृता काचित् काशिका, एका काशिका तु तत्र जयवामनादित्याभ्यां रचिता, सा न। अन्या काचित् काशिका, ततः परम् अन्या काचित् काशिका नन्दिकेश्वरेण लिखिता। तस्यां काशिकायाम् एतेषां चतुर्दशानां सूत्राणां व्याख्यानावसरे इत्थम् एकः श्लोकः लभ्यते। कः? नृत्तावसाने नटराजराजः ननादढक्कान् नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम् इति। इति तत्र श्लोकः दृश्यते, तेनापि ज्ञायते नाम माहेश्वरात् इमानि सूत्राणि लब्धानि वर्तन्ते इत्यर्थः। समीचीनं। तत्र व्याख्यां करोति श्लोकस्य। सामान्यम् अर्थं तु वयम् आदौ कथयामः, व्याख्यानुसारम् अर्थं पश्चात् चर्चयामः। श्लोकं पश्यन्तु। नृत्तावसाने अर्थात् नृत्यस्य अन्ते, अवसाने नाम अन्ते, नटराजराजः नटराजश्चासौ राजा च नटराजराजः अथवा नटराजानामपि राजा यः वर्तते सः शिवः। ननादढक्कां नवपञ्चवारं नाम ढक्कां नवपञ्चवारं ननाद, नवपञ्चवारं नाम चतुर्दशवारं। नव इति संख्यायां पञ्च इति संख्यायाः योगः क्रियते यदि, तर्हि चतुर्दश भवन्ति। अतः चतुर्दशवारं ढक्कां सः ननाद नाम ढक्कानादं कृतवान् इत्यर्थः। कः? सः नटराजराजः यः सनकादिसिद्धान् उद्धर्तुकामः वर्तते। नाम सनकादिसिद्धयः ये वर्तन्ते, सनकादयः ये सिद्धाः पुरुषाः, सिद्धाः योगिनः वर्तन्ते, तेषाम् उद्धारं कर्तुं कामः यस्य वर्तते नाम इच्छा यस्य वर्तते, तादृशः सः नटराजः यः नवपञ्चवारं तत्र ढक्कानादं कृतवान्। तेन ढक्कानादेन पाणिनिना तानि सूत्राणि प्राप्तानि, अधिगतानि इति। अतः एतत् शिवसूत्रजालं विमर्शे इति। नाम शिवसूत्रजालं यद्वर्तते तत् शिवसूत्रजालम् अहं जानामि इत्यर्थः। तद् व्याख्याने अपि तत्र स्पष्टता करिष्यते। इदानीं व्याख्यानम् अनुसरामः। व्याख्याता कथयति, तत्र इतोपि अर्थस्य श्लोकस्पष्टता भविष्यति। किं कथयति? अत्र ननाद इति अन्तर्भावितरण्यर्थो न दधातुः। ननाद इत्यत्र निजन्तार्थः स्वीकर्तव्यः इति इत्यर्थः।
नाम ननाद तत्र नादं कृतवान् इति अर्थः न नादं कारितवान् इति। अतः तत्र णिच् नास्ति, परन्तु णिजर्थः तत्र अन्तः स्थितः वर्तते। णिजभावेपि तत्र धातौ एव णिचः अर्थः अन्तर्भूतः भवति। तां व्यवस्थां वयम् अग्रिमेषु प्रकरणेषु पठिष्यामः, अग्रे ज्ञास्यते। अतः किं कथयति अत्र ननाद इति अन्तर्भावितण्यर्थो नदधातुः, नाम नदधातुः यः वर्तते सः धातुः अन्तर्भावितण्यर्थः वर्तते। नाम तस्मिन् णिच् न दृश्यते, परन्तु तस्य अन्तः णिजर्थः विद्यते इत्यर्थः। तर्हि कः अर्थः अग्रे पश्यन्तु। ढक्कान् नादयामास इत्यर्थः। या ढक्का वर्तते तस्याः ढक्कायाः नादं कृतवान् इत्यर्थः इति। अग्रे कथयति नवपञ्चवारम् इत्यस्य कोऽर्थः। 14 कृत्वः। 14 कृत्वः इत्यस्य कः अर्थः। नवपञ्चवारम् इत्यर्थः अथवा 14 वारम् इत्यर्थः। 14 कृत्वः इत्यत्र कृत्वसुचप्रत्ययः वर्तते। तस्य कृत्वसुचः प्रत्ययस्य विधानं तु तद्धितेषु अस्माभिः पठिष्यते। संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच इति एकं सूत्रं तद्धितेषु आगमिष्यति, तत्रैव स्फुटीभविष्यति। अग्रे कथयति एतत् शिवढक्कोत्थितं वर्णजालं। नाम शिवढक्कातः उत्थितं यद् वर्तते, समुत्थितं वर्तते, किं वर्णजालं, किम् अयुणृलृक् इत्याख्यं वर्णजालं शिवसूत्रजालतया, नाम जाल एव अयम् इति कृत्वा विमर्शे जानामि, अहं जानामि, नाम विमर्शे इत्यस्य अर्थः अहं जानामि इत्यर्थः इति तत्र ग्रन्थकारस्य वचनं वर्तते। नन्दिकेश्वरकृतकाशिका या वर्तते तस्यां काशिकायाम् अयं श्लोकः उक्तः वर्तते। तत्र च अस्मिन् श्लोके एषः विचारः कृतः वर्तते। तत्रापि इदं प्रामाण्यं लभ्यते यत् शिवढक्कातः इमानि सूत्राणि प्राप्तानि केन, सूत्रकारेण। अग्रे कथयति आर्षस्तं। विमर्शशब्द उपसर्गपूर्वक तत्र मृषधातुः तत्र परस्मैपदी वर्तते। तर्हि कथम् अत्र आत्मनेपदत्वं प्रयुक्तं वर्तते इति चेत् आर्षत्वात् तत्र आत्मनेपदत्वं भवति विमर्शे इति। तं इति यः प्रत्ययसमुदायः वर्तते तस्य आत्मनेपदसंज्ञा भवति। तिप्तसि सिप्तस्थ मिप्वस्मस् एतेषां नवानां तु परस्मैपदसंज्ञा भवति। तत्सर्वमपि तिङन्तप्रकरणे विस्तरेण स्पष्टीभविष्यति। अधुना यः विषयः प्रकृते प्रचलति तस्य विषयस्य अवगमनाय प्रयत्नः कर्तव्यः। यः विषयः सद्यः नावगम्यते तस्य विषयस्य तु अग्रे स्पष्टताः भविष्यन्ति। भवतु। अपि च अन्तर्भावितण्यर्थः यः उक्तः, नाम अत्र णिजर्थः वर्तते। तर्हि तु यद् उक्तवान् ग्रन्थकारः, नाम ढक्कान् नादयामास, तर्हि ढक्कानादं कारितवान् इत्यर्थः भवति, न तु ढक्कानादं कृतवान् इत्यर्थः भवति। कुतः, णिजर्थः तत्र खलु वर्तते, अतः। अपि च स्वार्थिकः यदि एषः णिच् अन्तर्भावितः यः णिच् सः स्वार्थिकः यदि अस्ति तर्हि तु तत्र ढक्कानादं कृतवान् इत्येव अर्थः वक्तुं शक्यते। परन्तु सः अर्थः यदि स्यात् तर्हि अन्तर्भावितण्यर्थस्य तत्र किं प्रयोजनम् इति तु द्रष्टव्यं। यदि तु हेतुमण्णिजर्थः तत्र वर्तते इति यदि अर्थः, तर्हि तु ढक्कान् नादयामास, तर्हि तु कः अर्थः आयाति, नाम सः ढक्कानादं स्वयं न कृतवान्, ढक्कानादं कारितवान्, एवं खलु। अतः णिजर्थे तत्र ढक्कां तदेव वस्तुतः ढक्कानादं न कारितवान्, सः ढक्कानादं कृतवान् एव, परन्तु ढक्कायाः नादार्थं तत्र णिजर्थः अपेक्षितः, ढक्कान् नादयामास। अन्यथा ढक्कान् ननाद इत्यत्र नदधातुः तत्र यः स्यात् तस्य अकर्मकत्वात्, तर्हि ढक्कां नादं कृतवान् इति अर्थः तत्र ढक्काम् इत्यत्र
तस्य ढक्कायाः कर्मत्वं कथं स्यात्, कर्मत्वात् तत्र द्वितीया कथं स्यात् इत्यस्ति वस्तुतः अत्र विषयः। नाम अतः अत्र णिजर्थः अवगन्तव्यः। यतः नदधातुः यः वर्तते सः अकर्मकः वर्तते, भ्वादौ पठितः टुनदौ टुनदि स्मृद्धौ इति नद इति धातुः, परन्तु टुनदि इति धातुः न अत्र गृहीतुं शक्यते। अतः तस्य तु लिटि ननन्द इति प्रयोगः भवति खलु। आम्, अत्र धातुः णद अव्यक्ते शब्दे इति भवति, टुनदि इति नास्ति, णद अव्यक्ते शब्दे। ढक्कातः अपि अव्यक्तः एव शब्दः निर्गच्छति खलु, अतः नदति इत्यादयः तस्य प्रयोगः भवन्ति। लिट् लकारे तु ननाद इति प्रयोगः भवति, अतः सः धातुः अकर्मकः वर्तते। अतः ढक्कां ननाद इति प्रयोगः कथं न भवति खलु, तस्य कर्म न सम्भवेत्, सः धातुः एव अकर्मकः वर्तते। अतः प्रकृते एषा युक्तिः आश्रीयते, नाम सत्यम् अकर्मकः, परन्तु अत्र णिजर्थः वर्तते, णिच् नास्ति णिजर्थः वर्तते, परन्तु सः अत्र धातोः अन्तः भाव्यते, अतः अन्तर्भावित णिच् सः वर्तते। तादृशी अपि व्यवस्था वर्तते, सा प्रयोगानुसारं सा व्यवस्था वर्तते, तां व्यवस्थां वयम् अग्रे तिङन्तेषु पठिष्यामः। अथवा तत्र ग्रन्थेषु तस्य अन्तर्भावित णिजर्थस्य अपि चर्चा अग्रे अग्रे भविष्यति। तर्हि अयं तु विषयः स्पष्टः यत् प्रकृते स्वार्थणिच् नास्ति, हेतुमण्णिज एव वर्तते। अतः हेतुमण्णिच् प्रेरणार्थकः णिच् भवति, अतः ननाद इत्यस्य अर्थः भवति नादयामास। अतः ढक्कानादं न कारितवान्, कृतवान् एव, परन्तु णिजर्थेन तत्र अयम् अर्थः लभ्यते, ढक्कां नादितवान्, ढक्कानादं कृतवान् इत्यर्थः। अन्यथा धातोः सकर्मकत्वात् तत्र धातोः अकर्मकत्वात् तत्र ढक्का इत्यस्य कर्मत्वं न स्यात्। अतः तत्र उक्तं मूले व्याख्यात्रा उक्तं यत् ननाद इति अन्तर्भावितण्यर्थः नदधातुः प्रकृते वर्तते। इतः अग्रे वयं पठिष्यामः। एवञ्च महेश्वरेण प्रोक्तानि महेश्वराणि इति निरस्तम् इत्यतः अग्रे श्वस्तनपाठे पठिष्यामः। अपि च इतोपि अस्मिन् विषये इमानि माहेश्वरसूत्राणि सन्ति वा न वा, अथवा अत्र आधुनिकानां वा प्राचीनानां कश्चन तत्र विवादः यः वर्तते तस्य विवादस्य विषये अपि अस्माभिः अत्र चर्चा निश्चयेन करिष्यते। तद् अग्रिमपाठे सम्भवेत्। अद्यतनपाठाय अत्रैव वयं विरामं यच्छन्तः स्मः। अत्रैव मङ्गलं करिष्यते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।